पितृस्तोत्र अर्चितानामृतानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथा नेषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायव्योनभरस्तथा धावा पृथिव्यश्च तथा नमस्यामि कृताञ्जलि देवर्षीणां जनिस्तृच्छं सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्तेह कृताञ्जलि प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरभ्यश्च सदा नमस्यामि कृताञ्जलि नमो गणेशसप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वम् एतदशेतम् एतु तेजसि ये चैते सोमसूर्याग्निमूर्तया जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणा तेभ्योऽखिलेभ्यो योगिभ्यो पितृभ्यो एतमानस नमो नमो नमस्ते मे प्रसीदन्तु स्वदाभुजा इति पितृस्तोत्र समाप्तम्।